अस्य यजमानस्य गृहस्य सर्वमङ्गलप्राप्तवाप्यार्थसिद्ध्यर्थं सकलैश्वर्यकृपाकटाक्षसिद्ध्यर्थं भगवद्भागवत चिन्तनाभिवृद्धिप्राप्तवाप्यार्थसिद्ध्यर्थम् उद्योगस्थिर अभिवृद्धिप्राप्तवाप्यार्थसिद्ध्यर्थं रुक्मणी सत्यभामा गोपास्वामी कृष्णस्वामी सन्निधत्तौः अष्टाशदेते विष्णुसहस्रनामार्चनं दक्षिणेन्मावं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। विश्वस्मै नमः। विष्णवे नमः। वषट्कराय नमः। भूतभव्य प्रभवे नमः। भूतप्रदे नमः। भूतकृते नमः। भावाय नमः। भूतात्मने नमः। भूतभावाय नमः। भूतात्मने नमः। परमात्मने नमः। मुक्तानां परमाध्याय नमः। अभ्याय नमः। पुरुषाय नमः। क्षेत्रज्ञाय नमः। अक्षराय नमः। योगाय नमः। योगदां नेत्राय नमः। प्रधानपुरुषेश्वराय नमः। नारसिंहपुरुषे नमः। केशवाय नमः। पुरुषोत्तमाय नमः। श्रीमते नमः। सर्वस्मै नमः। सर्वाय नमः। शिवाय नमः। स्थानवे नमः। भूतादये नमः। नित्याभ्याय नमः। सम्भवाय नमः। भावनाय नमः। प्रत्रय नमः। प्रभवे नमः। पप्रवे नमः। ईश्वराय नमः। स्वयंभवे नमः। सम्भवे नमः। आदित्याय नमः। क्षराक्षाय नमः। महादिदाय नमः। महाश्वनाय नमः। नमः। दात्रे नमः। दात्रे नमः। दादुत्तमाय नमः। परमेहाय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। प्रभवे नमः। विश्वकर्मणे नमः। मनवे नमः। स्त्रवेशाय नमः। स्थविरात्रुदाय नमः। मकराय नमः। शाश्वताय नमः। कृष्णाय नमः। लोहिताक्षाय नमः। प्रत्याय नमः। प्रबोधाय नमः। त्रिगुणात्मने नमः। पवित्रामङ्गलं परस्मै नमः। ईशानाय नमः। प्राणदाय नमः। प्राणाय नमः। ज्येष्ठाय नमः। श्रेष्ठाय नमः। प्रजाते नमः। हिरण्यगर्भाय नमः। भूगर्भाय नमः। माधवाय नमः। मधुसूदनाय नमः। विक्रमे नमः। धन्वने नमः। मेधाविदे नमः। क्रमाय नमः। अनुत्तमाय नमः। तुराध्यक्षाय नमः। कृतार्थिने नमः। आत्मने नमः। शेषाय नमः। रत्नाय नमः। शर्मणे नमः। विश्ववेदसे नमः। प्रजावाय नमः। अग्ने नमः। संवत्सराय नमः। व्याधाय नमः। प्रत्याय नमः। सर्वरसाय नमः। मजाय नमः। सर्वेश्वराय नमः। सिद्धये नमः। सिद्धाय नमः। सर्वादये नमः। अच्युताय नमः। क्षामयात्मने नमः। सर्वगुणस्ते नमः। सर्वस्मनसे नमः। सत्याय नमः। समात्मने नमः। समाय नमः। मोघाय नमः। पुण्डरीकाक्षाय नमः। शकर्मणे नमः। शाकृते नमः। रुद्राय नमः। परीशरसे नमः। पप्रवे नमः। शिवने सुशिष्टवशे नमः। बुधाय नमः। शाश्वतस्थानवे नमः। वरावरहाय नमः। महादवशे नमः। सर्वकाय नमः। सर्वभानवे नमः। दुःसक्षेणाय नमः। जनार्दनाय नमः। वेदवते नमः। अभ्यङ्गाय नमः। वेदङ्गाय नमः। लोकाध्यक्षाय नमः। सुराध्यक्षाय नमः। धर्माध्यक्षाय नमः। चतुर्मूर्ते नमः। चतुर्वाहनाय चतुर्दंष्टाय नमः। चतुर्भुषाय नमः। भाजिष्णवे नमः। भोजनाय नमः। भोक्त्रे नमः। सहिष्णवे नमः। जगदादि अनगाय नमः। जयाय नमः। जयत्रे नमः। विश्वे नमः। पुनर्वसे नमः। उभेन्द्राय नमः। वामनाय नमः। प्रांसवे नमः। मोघाय नमः। शुचये नमः। उचिताय नमः। अतीन्द्राय नमः। सर्गाय नमः। कृतात्मने नमः। नियमाय नमः। यमाय नमः। वेद्याय नमः। वैद्याय नमः। सदा योगिने नमः। विरग्ने नमः। माधवाय नमः। माधवे नमः। अतीन्द्रियाय नमः। महामायाय नमः। महोत्साय नमः। महाबलाय नमः। महाबुद्धये नमः। महावीर्याय नमः। महाशक्त्यै नमः। महात्मने नमः। अनिर्देशपुरुषे नमः। श्रीमदे नमः। मयात्मने महात्मने नमः। महेश्वासाय नमः। श्रीनिवासाय नमः। सदानन्दे नमः। अनिरुद्धाय नमः। सुरन्दनाय नमः। गोविन्दाय नमः। गोविन्दाम्बते नमः। मरीष्ये नमः। रमणाय नमः। साय नमः। सुपर्णाय नमः। भुजगोत्तमाय नमः। भुजगोत्तमाय नमः। हिरण्यनाभाय नमः। सुतपचे नमः। पद्मनाभाय नमः। प्रजापते नमः। अमृत्यवे नमः। सर्वत्रसे नमः। सिंहाय नमः। सन्दात्रे नमः। स्थिराय नमः। भुजाय नमः। दुर्मक्षणाय नमः। विश्वदात्मने नमः। सुराग्ने कृतगुतवे नमः। दाम्ने नमः। सत्याय नमः। सत्यपराक्रमाय नमः। निमिषाय नमः। निमिषाय नमः। शक्ने नमः। शश्वते नमः। नमः। क्राम्णे नमः। श्रीमदे नमः। न्यायाय नमः। नित्याय नमः। स्मराय नमः। सहस्रमुक्ते नमः। सुरात्मने नमः। सहस्राक्षाय नमः। सहस्रपदे नमः। आवर्तने नमः। रुद्रात्मने नमः। सम्प्रदाय नमः। समर्थाय नमः। समर्थाय नमः। वाहनये नमः। मणिलाय नमः। धरणित्राय नमः। सुप्रसन्नाय नमः। प्रसन्नात्मने नमः। विश्वदृशे नमः। विभवे नमः। सत्कर्त्रे नमः। सत्कृताय नमः। साधवे नमः। जाह्नवे नमः। नारायणाय नमः। नराय नमः। शङ्खेयाय नमः। प्रमेयाय नमः। विशिष्टाय नमः। शिष्याय नमः। शुद्धार्थे वृषायिणे नमः वृषभाय नमः विष्णवे नमः। ओं वृषपर्वणे नमः वृषोधराय नमः वर्तनाय नमः वर्तमानाय वित्ताय नमः। ओं सुधिसागराय नमः सुमुजाय नमः रुद्राय नमः अग्नये नमः। ओं महीधराय नमः सुधाय नमः सुराय नमः नैकरूपाय नमः। ओं बृहद्रूपाय नमः। ओं स्पष्टाक्षाय नमः। प्रकाशाय नमः ओजस्तेजोत्राय नमः प्रकाशात्मने नमः। ओं प्रकाशात्मने नमः। ओं प्रधानाय नमः गुप्ताय नमः अष्टाक्षराय नमः मन्त्राय नमः। ओं चन्द्रांशवे नमः भास्करकृते नमः सुद्भवाय नमः बाणवे नमः शशबिन्दवे नमः शूरसेनाय नमः। ओं औषधाय नमः जगत्स्यते सत्यधर्म पराक्रमाय नमः भूतभव्यवन्नाथाय नमः भवनाय नमः भावनाय नमः। ओं अनलाय नमः कामकृते नमः कामप्रदे नमः कान्ताय नमः कामप्रदाय नमः प्रभवे नमः कार्तिकार्जुनाय नमः यमाय महासनाय नमः। अदृश्याय नमः उत्तरूपाय नमः सहस्रजिते नमः अनन्तजिते नमः अष्टाय नमः। ओं शिष्टेष्टाय नमः शिरमिने नमः महेशाय नमः क्रोधग्ने नमः क्रोधकर्त्रे नमः शुभाय महीधराय नमः अच्युताय नमः प्रदिताय नमः प्रणाय नमः प्राणदाय नमः वासो नमः अभामिताय नमः। ओं अधिष्ठाय नमः प्रमथ्याय नमः प्रतिष्ठाय नमः स्कन्दाय नमः स्कन्दधराय नमः दुर्याय नमः वरदाय नमः वायुवाहनाय नमः। ओं वासुदेवाय नमः बृहद्वासुदेवाय नमः आदिदेवाय नमः पुरन्दराय नमः शोकाय नमः दाराय नमः दाराय नमः शूराय नमः शौर्याय नमः। ओं जनेश्वराय नमः अनुकूलाय नमः सदात्मविघ्नाय नमः रत्नयक्षाय नमः रत्नाभाय नमः। ओं अरविन्दाक्षाय नमः शरीरप्रदाय नमः अर्थे नमः रुद्धाय नमः रुद्धात्मने नमः महाक्षाय नमः कटध्वजाय नमः मधुराय नमः सर्वाय नमः। ओं भीमाय नमः समयज्ञाय नमः विभवाय नमः सर्वलक्षणे लक्ष्मीदते नमः। ओं संज्ञाय नमः अक्षराय नमः विविधाय नमः। ओं महाय नमः मेधवे नमः। ओं दामोदराय नमः सहाय नमः महीधराय नमः हमिदासनाय नमः नमः शोभनाय नमः देवाय नमः श्रीगर्भाय नमः करणाय नमः। ओं कारणाय नमः कर्त्रे नमः कर्त्रे नमः। ओं गानाय नमः गुणाय नमः व्यवसाय नमः व्यवस्थानाय नमः संस्थानाय नमः स्थानाय नमः प्रभाय नमः भरत्रे नमः रोष्टाय नमः दुष्टाय नमः दुष्टाय नमः सुवेक्षाय नमः रामाय नमः विरमाय नमः वृषाय नमः मार्गाय नमः मेधवे नमः। ओं अनाय नमः। ओं वीराय नमः सत्यवतां श्रेष्ठाय नमः धर्माय नमः धर्मोद्भाय नमः वैकुण्ठाय नमः पुरुषाय नमः प्राणाय नमः प्राणदाय नमः प्राणाय नमः प्राणप्रदाय नमः। ओं हिरण्यगर्भाय नमः। ओं सद्वज्ञाय नमः व्याप्ताय नमः वायुगर्भोक्षयाय नमः ऋतवे नमः। ओं सुदर्शनाय नमः कालाय नमः। ओं परमेष्ठिने नमः परिग्रहाय नमः उग्राय नमः संवत्सराय नमः। ओं दक्षाय नमः विश्रामाय नमः सुलक्षणे विस्ताराय स्थावरस्थान प्रमाणाय नमः बीजभ्याय नमः अर्थाय नमः अर्थाय नमः महाघोषाय नमः महागोवाय नमः। ओं महादानाय नमः निर्गुणाय नमः सविष्टाय नमः भूवे नमः धर्माय नमः महाय नमः नक्षत्रिणे नमः। ओं क्षमाय नमः क्षमाय नमः सुमिनाय ख्याय नमः ज्ञाय नमः हर्याय नमः। ओं कृतवे नमः सत्राय नमः सदानदे नमः। ओं सर्वदर्शिने नमः मुकुदात्मने नमः सर्वज्ञाय नमः ज्ञानब्रह्माय नमः सुदाय नमः सुमुखाय नमः सूक्ष्माय नमः सुगोक्षाय नमः सुगदाय नमः सुप्रदे नमः। ओं मनोहराय नमः जितक्रोधाय नमः वीरवाग्धाराय स्वामिनाय नमः। ओं स्वसाय नमः व्यापिने नमः नैकात्मने नमः वत्सलाय नमः वत्सलाय नमः वत्सने नमः रत्नगर्भाय नमः गणेश्वराय धर्मज्ञाय धर्मिणे नमः। ओं सदे नमः सदे नमः अक्षराय नमः अक्षराय नमः विद्यार्थाय नमः शास्त्रां सिद्धार्थाय नमः दक्षिणाय नमः। ओं कवस्तिने नमः स्वस्तिदाय नमः सिंहाय नमः भूतमहेश्वराय नमः आदिदेवाय नमः महादेवाय नमः देवेशाय नमः। ओं देवकृद्गुरवे नमः उत्तराय गोप्ताय गोप्त्राय ज्ञानतमाय पुरातन सर्वप्रवक्त्राय कविताय पूरिदक्षिणाय नमः सोमाय नमः। ओं अमृताय अमृतवाय नमः सोमाय नमः पुरिदाय पुरुषोत्तमाय नमः विनयाय नमः जयाय नमः सत्यसन्धाय नमः दासराय सर्वदामदे नमः। ओं जीवाय नमः निदाक्षाय मुकुन्दाय अमृतविक्राम भुवनदे नमः आनन्दात्मने नमः। ओं महादिशाय नमः अंधकाय नमः जाय नमः मार्षाय नमः स्वाभ्याय नमः जितामित्राय नमः प्रमोदनाय नमः नन्दाय नमः नन्दनाय नमः नन्दाय नमः सत्यधर्मिणे नमः त्रिविक्रमाय नमः महर्ष्ये नमः। ओं कपिलाचार्याय नमः दक्षिणे नमः। ओं मेदिनीपदे नमः त्रिपदाय नमः दशाध्यक्षाय नमः। ओं महाशुराय नमः तात्पदे नमः महारागाय नमः। ओं गोविन्दाय नमः सुषेणाय नमः गणकाङ्गदे गुह्याय नमः रुधिराय नमः प्रवीणाय नमः गुप्ताय नमः चक्रधराय नमः देशाय नमः स्वामिनाय नमः जिताय नमः। कृष्णाय नमः संरक्षणाय नमः क्रीडाय नमः अच्युताय नमः। ओं वरुणाय नमः वारुणाय नमः। ओं वृक्षाय नमः क्षराक्षाय नमः महामनसे भगवते नमः आनन्देन नमः हलायुधाय नमः आदित्याय नमः ज्योतिरात्याय नमः सहिष्णुवे सप्तमाय नमः सदानन्दपुरुषाय नमः तारुणाय नमः तरप्रसाय नमः। ओं सर्वव्यासाय नमः शश्वतो निजेन्द्रियाणाय नमः सामगाय नमः सामने नमः। ओं निर्वाणाय नमः वैशाय नमः वृषाय नमः सन्न्यासप्रदे नमः। ओं शमाय नमः शान्ताय नमः निष्ठाय नमः। ओं शान्त्यै नमः प्राणाय नमः सोमाय नमः। ओं शान्तिदाय नमः। ओं श्रेष्ठाय नमः कुन्दाय नमः कुलेश कविताय नमः गुप्ताय नमः। ओं शावाक्षाय नमः क्षत्रियाय नमः निर्भिन्नाय नमः। ओं निवृतात्मने नमः संक्षेत्रे नमः क्षेमकृते नमः। ओं शिवाय नमः श्रीवत्साय नमः श्रीवासाय शिवदे नमः श्रीदामराय नमः श्रेय श्रीमदे नमः। ओं श्रीनिवदाय नमः। ओं श्रीनिवासाय नमः श्रीनिधे श्रीवराय नमः। ओं श्रेयसे श्रीमदे नमः लोकाध्यक्षाय नमः सुक्षाय नमः शृङ्गाय नमः सदान्तिने नन्दिने नमः गणेश्वराय सिद्धात्मने नमः दयात्मने नमः। ओं सत्कीर्तने नमः सिंहसंस्याय नमः उदयनाय नमः सर्वसक्षिणाधीशाय नमः सर्वभूषाय नमः भूषाय नमः उदयाय नमः शोभनाय नमः शोभनाशाय चिस्मदच्युताय कुम्भाय नमः चिदात्मने नमः मद्यात्मने सत् अनिरुद्धाय नमः परमत्याय नमः प्रद्युम्नाय नमः अमृतविक्रमाय नमः कारुण्यमत्ने नमः वीराय नमः शौर्याय नमः सूरजने स्मराय नमः त्रिलोकात्मने नमः त्रिलोकेशाय नमः केशवाय नमः केशवने नमः हरये नमः ओं कामदेवाय नमः कामबालाय नमः कामिने नमः भ्रान्ताय नमः पिदागमाय नमः हृदयपुष्टाय नमः विष्णवे नमः वीराय नमः आनन्दाय नमः धनञ्जयाय नमः ब्रह्मण्याय नमः ब्रह्मणे नमः ब्रह्मणे नमः ब्रह्माय नमः ब्रह्मज्ञानाय नमः ब्रह्मपदे नमः ब्रह्मण्याय नमः ब्रह्मणे नमः ब्रह्मयज्ञाय नमः ब्रह्मणप्रियाय नमः महाकर्मणे महाकर्मणे महातेजाय महाकराय नमः महाक्रतवे महायज्ञिने महायज्ञाय नमः महाविषये नमः स्तभ्याय नमः स्तवप्रियाय नमः स्तोत्राय नमः स्तुतये नमः स्तोत्रे नमः रणप्रियाय नमः पूर्णाय नमः पवित्रे नमः पुण्याय नमः पुण्यरत्ने नमः नामयाय नमः मनोचवतितवे नमः वसुप्रदाय नमः वसुप्रदे नमः वासुदेवाय नमः वसुदेवाय नमः सुमनसे नमः विषाय नमः विषये नमः सत्कृते नमः सत्कृते सत्ताय नमः सत्कृताय नमः सत्कृताय नमः सुराय सुश्रेष्ठाय नमः श्रीनिवासाय नमः श्रियावासाय नमः बुधावासाय नमः सर्वासु निलयाय नमः मंगलाय नमः तत्पत्न्यै नमः तत्पदाय नमः तत्प्रदाय तृप्ताय नमः रुद्राय नमः अपराजिताय नमः शिवमुक्ति महामुक्तिने नमः दीप्तमूर्तिने नमः अमूर्तिने नमः अनेकमूर्तिने नमः अभ्याय नमः शतमूर्ति सनाद एकस्मिन् एकस्पाय काय कस्मै यस्मै तस्मै पदवित्तमाय नमः लोकं लोकनाथाय माधव भक्तवत्स स्वर्णवर्णाय नमः नमः राङ्गाय नमः चन्दनाङ्गदे नमः वीरग्ने नमः शमाय नमः शून्याय नमः ताक्षणे नमः श्लाय नमः श्लाय नमः अमाने मानमान्याय नमः लोकस्वामिने नमः श्लोकृते नमः सुगेशमिदाय नद्याय नमः सत्यमसिद्धराधर तेजोक्षधीधराय नमः सर्वप्रधाम्बराय नमः प्रक्राय नमः निक्राय नमः नक्राय नमः व्याक्राय नमः नैकशृङ्गाय नमः गदाकृताय नमः चतुर्भाव चतुर्भाव चतुर्भावाय नमः चतुर्वेदे नमः एकर्तने समावर्तने नमः निरुक्त दुर्धराय नमः दुर्गा विक्रमाय नमः दुर्लभाय नमः दुर्गमाय नमः दुर्गाय नमः दुरावासाय दुरात्मने नमः शुभाङ्गाय नमः लोकशाय नमः सुन्दर महाकर्मृतकर्मणे गदात्मकबाय नमः सुन्दराय नमः सुन्दाय नमः रत्ननाभाय नमः सुलोचनाय नमः अख्याय नमः आसनाय नमः शून्ये नमः सर्वज्ञिने नमः सर्वबन्धुरक्षोभ्याय नमः सर्वागेश्वराय नमः महाकृते महाक्रधाय नमः महाभूत महानिधे कुमुदाय नमः कुन्दराय नमः कुन्दाय नमः वचन्य भवनाय नमः अनिलाय नमः अमृतां शुभाय नमः अमृतक्षाय नमः सर्वज्ञाय नमः सुलभाय सुलभाय नमः सुहृदाय नमः सिद्धाय नमः सत्यप्रियाय नमः सत्यदाय नमः क्रोधराय नमः कुन्दराय श्रुताय अनुरागनिक्षाय नमः सहस्राक्षे सप्तदिव्ये नमः सप्तैकस्य नमः सप्तानाय मूर्तिने नमः मच्छिष्मते वैकृते वैनाशनाय नमः प्रदे नमः कृषाय नमः स्थूलाय नमः निर्गुणाय नमः मादे नमः अत्रोध्याय नमः स्वस्थरूपाय नमः स्वास्थाय नमः प्राकंसाय नमः स्वस्थाय नमः भारतस्वे नमः योगीशाय नमः सर्वकामाय नमः आश्रमाय नमः श्रमाय नमः शमाय नमः स्वर्णाय वायुवाहन दमन्तदाय नमः दमेत्रे नमः राजिताय नमः सर्वसहाय नमः नेत्राय नमः नियमाय नमः नियमाय नमः सत्याय नमः सत्याय नमः सत्यधर्मप्राय नमः प्रियहाय नमः अर्हाय नमः प्रियकृते नमः प्रियर्थाय नमः व्यासगते नमः ज्योतिषे नमः स्तुसे नमः सुदर्शने उद्वय नमः रवये नमः विरोचनाय नमः सूर्याय नमः सत्रलोचनाय नमः अन्धाय नमः सुदर्शने भक्तिने नमः सुगताय नमः नैत्यरजाय नमः अक्रजाय नमः निर्भिन्नाय नमः सदामत्सिजाय नमः सुदाय नमः सनातमयाय नमः कपिलाय नमः कवये नमः अभ्याय नमः स्वस्तिदाय नमः स्वस्ति स्वस्तये नमः स्वस्तविजय नमः स्वस्तिलक्ष्मण आरोग्यकुण्डने क्षत्रिणे विक्रमणे नमः ऊर्जितशासनाय नमः सत्तादिराय नमः सत्यसाय नमः सुशीलाय नमः सर्वदेहाय नमः कुराय नमः दक्षिणाय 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 नमः वित्तोत्तमाय नमः विधवयाय नमः पुण्यश्रवणकीर्तनाय नमः पुण्याय दुष्स्वप्नाशनाय वीरग्ने रक्षाय सप्तयो नमः जीवाय भगवतिने आनन्दरूपाय आनन्दश्री अचिरपन्यके भयावह सदु श्रेय नमः गभीरात्मने नमः दिशाय व्याधिशाय नमः दिशाय नमः अनादय नमः पूर्वस्मै लक्ष्म्यै नमः ऋषिराङ्गदाय नमः जनयाय नमः जन्मादय भीमाय भीमपराक्रमाय नमः आधाराय दात्रे पुष्पधाराय नमः क्षाराय नमः उग्राय नमः प्राणदाय नमः प्राणवाय नमः प्राणनिलयाय नमः प्राणप्रदाय नमः प्राणजीवाय नमः तत्त्वाय नमः तत्त्वाय विष्णुपूर्वस्ताराय नमः सवित्राय नमः प्रदामहाय नमः विद्याय नमः ज्ञानाय नमः नमः ज्ञानाय नमः देवाय नमः हृदय नमः हृदय नमः यज्ञे यज्ञपूजाय नमः यज्ञसाधनाय ध्यानकृते निर्गुप्त्याय मनाय नमः आत्मीय स्वयं जाताय वैराणाय सामाय नमः देवकी नन्दनाय नमः श्रेष्ठाय नमः पुष्टिशाय नमः भवनसङ्गने नमः चक्रिणे नमः सार्णरङ्ग तथा तदागमनीं अक्षोभ्यां सर्वप्रणोदाय नमः वनमाली गदेशां देशं चक्रे जनन्दगे श्रीमान् नारायण विष्णु वासुदेवो विरक्षतु। सेविच्कुम्भो सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वाभेभ्यो मोक्षयिष्यामि वासः। கண்ணன்களினை நன்னம் மனமுடையீர் என்னும் திருநாமம் திண்ணம் நாரணமே சர்வம் நவநீதமே நவநீத கிருஷ்ணன் கடாட்சம் என்றும்.